नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुद्नाळ्। संसदा ह्यः बैंकर्स बुक्स एविडेंस विधेयकं 20-26 पारितं गतं यत् लोकसभानन्तरं राज्यसभया अपि स्वीकृतं। वित्तमन्त्रिणा निर्मला सीतारामन इत्यनया उपस्थापितेन विधेयकेन डिजिटल बैंकिंग अभिलेखानां साक्ष्यरूपेण विधिक स्वीकार्यता संपुष्टा भवति। इतः प्राक् नीट विषये विपक्षस्य कोलाहलेन राज्यसभायाः कार्याचरणं बहुवारं स्थगितम् अभवत्। लोकसभया ह्यः अधिकरण परिष्कार विधेयकं 26-2000 ध्वनिमतेन पारितम्। विविधानाम् अधिकरणाध्यक्षाणां सदस्यानां च अर्हतासु नियुक्तौ सेवापक्षाश्रयेषु च पारदर्शितां स्वायत्तताम् एकरूपतां च आनेतुम् अथ च तेषां कार्यप्रणाल्यां दक्षतां वर्धनम् अस्य विधेयकस्य मुख्योद्देश्यं वर्तते। अस्य विधेः अन्तर्गतम् एकस्य राष्ट्रीय अधिकारिण आयोगस्य स्थापनायाः अपि प्रस्तावः वर्तते। नीट परीक्षा प्रकरणे प्रदर्शनरतानां छात्राणाम् उपरि आरक्षकाणां कथित कार्याचरणम् अवलम्ब्य विपक्षस्य कोलाहले विचारविमर्शं विनैव एतद् विधेयकं पारितम्। पीठासीनाधिकारी जगदम्बिका पालः अवोचत् यत् संसदीय कार्यमन्त्री किरेन रिजिजुः विपक्षस्य याचनां पूर्वमेव स्वीकृतवान्। अथ च केन्द्रीय गृहमन्त्री अमित शाहः छात्र प्रदर्शन सम्बन्धे वक्तव्यं दातुं सन्नद्धः अस्ति, किन्तु अविरत कोलाहलेन साङ्कुलं सदनम् अवलोक्य सभापतिना ह्यः आदिनाय सदनस्य कार्याचरणं स्थगितम्। केन्द्रीय मन्त्री किरेन रिजिजुः स्पष्टीकृतवान् यत् छात्र प्रदर्शन प्रकरणे संसदि चर्चां कर्तुं प्रशासनं तत्परम् अस्ति। कार्यमन्त्रणा समित्याः उपवेशनात् परं तेन विपक्षेण सह सदनस्य कार्यं निर्बाधं सञ्चालयितुं सविनयम् आह्वानं कृतम्, येन गृहमन्त्री अमित शाहः एतद्विषये आधिकारिकं वक्तव्यं प्रदातुं शक्नुयात्। प्रधानमन्त्री नरेन्द्र मोदी परह्यः नवदेहल्यां 26-2000 राष्ट्रमण्डल क्रीडा पदक विजेतृभिः सह अमिलत्। तेन सप्रश्नयं समुदीरितं यत् वास्तविक प्रतिष्ठा क्रीडाभावेन एव लभ्यते। स्कॉटलैण्डस्य ग्लासगो नगरे सम्पन्नासु एतासु स्पर्धासु भारतेन 13 स्वर्ण 17 रजत 9 कांस्य पदकैः सह आहत्य 39 पदकानि विजित्य चतुर्थं स्थानं लब्धम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना खेलो इंडिया अभियानस्य विस्ताराय क्रीडकाः प्रोत्साहिताः। विश्व सिंह दिवसावसरे प्रधानमन्त्री नरेन्द्र मोदी ह्यः न्यगादीत् यत् भारते एशियाई सिंहानां संख्या निरन्तरं वर्धते, सहैव तेषाम् आवासक्षेत्रमपि विस्तारम् अवाप्नोति। झारखण्ड राज्ये JSSC CGL परीक्षायाः निरस्तीकरणाय CBI अन्वेषणाय च छात्र आन्दोलनस्य 17 दिनं ह्यः आसीत्। राञ्चीनगरे विधानसभां प्रति पादयात्रां कुर्वत्सु छात्रेषु आरक्षकबलेन जलप्रक्षेपणास्त्रस्य प्रयोगः कृतः। अशेषे हि देशे हर घर तिरंगा इत्यभियानं सर्वत्र अत्यन्तम् उत्साहप्रदं गतिं भजते। येन राष्ट्रिय गौरवस्य ऐक्यभावनायाः च सामूहिक उत्सवे समाजस्य सर्वेषां वर्गाणां जनाः सहभागिनः भवन्ति। एतद् अभियानम् अस्य मासस्य 17 दिनाङ्कं यावत् प्रचलयिष्यति। यत् अस्मिन् वर्षे वन्दे मातरं राष्ट्रगीतस्य
शतवार्षिकी समारोहेण सह सम्पद्यते। येन सर्वस्य देशभक्तस्य हृदयम् अत्यन्तं प्रमुदितम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी विकसित भारतस्य संकल्पपूर्त्यै अस्मिन् अभियाने जनसहभागितायै आह्वानम् अकरोत्। केन्द्रीय गृहमन्त्रिणा अमित शाहेन देशवासिनः ध्वजयात्रा माध्यमेन वन्दे मातरं गानेन च एतं राष्ट्रिय महोत्सवं संवर्धयितुम् आग्रहो विहितः। सहैव असौ स्वगृहेषु राष्ट्रध्वजम् उत्तोल्य हरघरतिरंगा.com जालपुटे सेल्फी इति आत्मचित्रं प्रेषयितुम् अपि आहूतवान्। जम्मू कश्मीर राज्यस्य सर्वेषु जनपदेषु ध्वजयात्राः देशभक्ति पूर्ण कार्यक्रमाश्च आयोज्यन्ते, यत्र जनसामान्यैः सह शैक्षणिक संस्थानां सर्वकारीय कार्यालयैः च राष्ट्रध्वजाः प्रदर्शितः इति वार्ताः। धन्यवादाः।